यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि तु सर्वशः युधिष्ठिरं शान्तनवं पुनरेवाभ्यभाषतः। उवाच किमेकं दैवतं लोके किं वापेक्यं परायणं सुवन्तः कमर्चन्त प्राप्नुयुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्नुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः। तमेव चार्चयन् नित्यं भक्ता पुरुषमव्ययम् ध्यायान् सुवर्णमस्यं च यजमानस्य